व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे विभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविषदैरंशविप्लावयन्माम् आविर्भूयाद्धनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम इति आमुख पटले संबद्धा समे विद्वांस समे जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम इति आमुख पटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। एतस्मिन् महाभाष्य व्याख्याने अत्र विचारः चलति ईदुदे द्विवचनं प्रगृहीयम् इति सूत्र विषये, यत् अत्र तपरकरणं किमर्थं वर्तते, तस्य समाधानम् अपि जातं यत् कुलतस्य निवृत्त्यर्थम् अत्र वर्तते तपरकरणं, तेन तत्कालानां सवर्णानामेव ग्रहणं स्यात्, उदात्तानुदात स्वरितानां अन्येषां न स्यात्। यतो हि तत्र ये प्लुताः सन्ति ते तत्कालाः न सन्ति, तेषां ग्रहणं न स्यात्, एतदर्थं तत्र कृतं वर्तते। अत्र विचारः सञ्जातः तस्मिन् विषये, अत्र उक्तमस्ति यदि पुनर्हस्वानां अतपराणां प्रगृहसंज्ञा उच्यते तदा किं स्यात्, तदा भाष्यकारः कथयति अकुर्वन् अकुर्वहि अकुर्महि, अत्र अकुर्वहि इति यत् वर्तते तद्विवचनस्य रूपं वर्तते। अकुर्वहि अत्र इत्यत्रापि प्रगृह्यसंज्ञा स्यात् प्लुत् प्रगृह सूत्रेण अत्र प्रकृतिभावः स्यात्, यतो हि अकुर्वहि इत्यत्र यः हि घटकः इकारः सः तत्र द्विवचनस्य अवयवः भवति, अतः त्रापि स्यात्। एतदर्थम् अत्र तपरकरणम् आवश्यकं वर्तते। पुनः तत्राक्षेपः भवति तस्मात् दीर्घाणामेव तपराणां प्रगृहसंज्ञा वक्तव्या, दीर्घाणां चोच्यमाना प्लुतानां न प्राप्नोति, इत्थम् उक्तम् आसीत्। तो तपरकरणसामर्थ्यात् केवलं दीर्घाणामेव प्रगृहसंज्ञा भवति, दीर्घाणां च उच्यमाना या प्लुतस् प्रगृहसंज्ञा सा प्लुतानां न भविष्यति, तत्र न प्राप्नोति। एवम् अत्र तत्र विचारः सञ्जातः, अत्र पुनः अपि समाधानं भवति एवं तर्हि किं न एतेन यत्नेन यत् सिद्धाः प्लुताः स्वरसन्धिषु, अर्थात् यत् तपरकरणेनैव सर्वं समाधानं भवति, तर्हि प्लुत् प्रगृहः च नित्यम् इत्यत्र प्रगृहसंज्ञा प्लुत् तत्र प्रकृतिभावविधानात् अनेन यत्र तत्र ज्ञाप्यते यत् सिद्धाः प्लुताः स्वरसन्धिषु, तस्य किं प्रयोजनं स्यात्। तदा उच्यते असिद्धः प्लुतः, यतो हि प्लुत् प्रगृहाय नित्यम् इति सूत्रं यद्वर्तते तत्तु भवतु नाम, किन्तु अत्र ईदुद्वचनं प्रगृह्यं यत् सूत्रं वर्तते तत् सपादसप्ताध्यायस्थं सूत्रं वर्तते। प्लुतविधायकं यत् सूत्रं वर्तते तत् अष्टमाध्याये तत्र उपदिष्टं वर्तते, समाध्येतोः पूर्वत्रासिद्धमिति दृष्ट्या तस्य असिद्धत्वं भवति, अत एव अत्र तस्य असिद्धः तत्काले भवन्ति इत्युच्यते। प्रश्नः भवति तत्र असिद्धं कथं स्यात्, यतो हि तत्र ज्ञापकं वर्तते प्लुत् प्रज्ञा च नित्यं, तत्सूत्रं तत्र व्यर्थीभूय ज्ञापयति यत् सिद्धः प्लुतः स्वरसन्धिविषये प्लुतः सिद्धः भवति। एतस्य समाधानं भाष्यकारः सम्यक्तया विदधात्, सः कथयति प्लुतभावि प्रकृत्या इत्येवम् एतद्विज्ञायते।
अत्र प्रश्न भवति प्लुत भावी इत्यस्य कः अर्थः। कैयटः एतस्य सम्यक् व्याख्यानं विदधाति। सः कहते थे प्लुतो भावी यस्य सः प्लुत भावी अर्थात स्थानी यत्र तत्र प्रकृति भाव विधीयते एवं भूतः प्लुतः स्थानी भवति प्लुत भावी अर्थात यस्य प्लुतस्य स्थाने प्रकृति भाव भवति एवं भूतः प्लुतः तत्र प्लुत भावी भवति प्लुतः भावी यस्य सः प्लुत भावी एवं रूपेण तत्र व्याख्यानं भवति तस्य प्रकृति भाव भवति। तत्र पुनः शंकते कैयटः ननु प्लुतस्य असिद्धत्वात् अस्थानी अपि प्लुत भावित्वात् प्लुत व्यवदेशं कथं लभते। यदा प्लुतः असिद्धः भवति यतोहि अत्र तत्र प्लुत प्रज्ञः सत्यम् इति दृष्ट्या तत्र प्लुतस्य असिद्धत्वं जायेत। तर्हि प्लुत भावित्वात् प्लुत व्यवदेशं कथं तत्र स्यात्? तदा उच्यते अत्र दोषः नास्ति, नैष दोषः। प्लुतः अस्य भावीति बुद्ध्या प्रकल्पनमेत अथा तथा बुद्धि क्रियते। वस्तुतः तत्र प्लुतस्य असिद्धत्वं नास्ति, अतएव सिद्धा प्लुतः सरस्वती इत्युच्यते। न च तत्र प्लुतस्य असिद्धत्वं, चेत् तत्र प्लुतस्य असिद्धत्वं स्यात् तर्हि प्लुतः असिद्ध इति व्यवहारोऽपि न भवेत्। अस्माद् हेतोः अत्र प्लुत भावी इत्येवं रूपेण तत्र प्रकल्पनं भवति। अन्या रीत्या यत् समाधानं जातं तस्मिन् विषये पुनः आक्षेपः भवति, कथं यत् तत् प्रयोजनमुक्तं तथा प्लुत प्रज्ञा च नित्यम् इति सूत्रं। तत्र यदा ज्ञापयति सिद्धः सदा सिद्धः प्लुतः स्वरसन्धिषु तत्र अग्रे भाष्यकारः अत्र प्लुत प्रज्ञा नित्यम् इति ज्ञापनस्य प्रयोजनम् अग्रे वक्ति। अप्लुतादप्लुते अर्थात् अतोरोरप्लुतादप्लुते इत्यत्र अप्लुतादप्लुते इत्येतन्न वक्तव्यं भवति इत्थं कथयति। एतस्य तत्र किं तत्र प्रयोजनं भवेत्? अर्थात् एतत् कथनं तु भगवता भाष्यकारस्य व्यर्थः स्यात्। उच्यते क्रियते तन्न्यास एव अप्लुतादप्लुते अर्थात् अतोरोरप्लुतादप्लुत्यत्र अप्लुतात् अप्लुते इति न्यासः क्रियते, तस्य तत्र व्यय्यर्थापत्तिः न भवति एव रूपेण समर्थः। पुनः तत्र आक्षेपः भवति एवमपि यत् सिद्धे प्रगृह्यकार्यं तत् प्लुतस्य न प्राप्नोति अर्थात् तस्य सिद्धे प्रगृह्यकार्यं भवति प्लुतस्य, तर्हि तत् कथं भविष्यति? तर्हि किम् एवं भूतं सूत्रम् यत् प्लुतस्य प्रगृह्यकार्यं तत्र प्राप्नोति यत् सन्न भविष्यति? सूत्रं वर्तते अणोप्रगृह्यस्यानुनासिकः अर्थात् प्रगृह्यभिन्नस्य अणः अनुनासिकस्य विधानं भवति। एतत् कथं स्यात्? प्रगृह्यभिन्नं तत्र भवति प्लुतः, तर्हि प्लुतस्य अनुनासिकः स्यात् तद्विधानं न स्यात्, तस्य असिद्धत्वात् प्लुतस्य किमत्र करणीयम्? अत्रोच्यते एवं तर्हि किं न एतेन कार्यकालं संज्ञापरिभाषम् अर्थात् कार्यकालं संज्ञापरिभाषम् इति आदाय प्लुतस्य सिद्धत्वं यत् साधितं तत्र अस्माभिः कार्यकालपक्षः न स्वीक्रियते अपि तु यथोद्देशपक्षः एव स्वीक्रियते। अतः भगवान् भाष्यकारः व्याख्याति एवं तर्हि किं न एतेन कार्यकालं संज्ञापरिभाषम् यथोद्देशमेव संज्ञापरिभाषम् अर्थात् एतस्मिन् विषये तत्र यथोद्देशपक्षः एव स्वीकरणीयः। अत्र च असौ असिद्धः, यथोद्देशपक्षे तत्र प्लुतः असिद्धः एव भवति, तो प्लुतस्य असिद्धत्वात् तत्र दीर्घाः एव भवन्ति, ते प्लुताः न भवन्ति। पौत्रीकारः इत्यत्र विषये यथा तत्र दत्तं वर्तते या न तत्र अन्यत्र अन्यस्मिन् विषये यथा अत्र प्रयोगः अत्र दत्तः अस्ति तस्मिन् विषये प्लुतविषये तत्र स्थितिः एवं रूपेण स्यात्।
तत्र इत्थमुच्यते। अतः अत्र किं करणीयम् इति प्रश्नः भवति। तत्र यथोद्देशपक्षः एव अत्र स्वीकरणीयः। यथोद्देशपक्षे तत्र पुलुतस्य असिद्धिः भवति। पुलुतस्य असिद्धत्वात् तत्र ते द्विवचनान्ताः शब्दाः तत्र दीर्घाः एव भवन्ति। तत्र तेषाम् अनेन सूत्रेण प्रगृह्यसंज्ञायाः सत्वात् अनन्तरं प्रगृह्यसंज्ञायाः सूत्रेण प्रकृतिभावः भवति। एवं भूतः विचारः अत्र सञ्जातः। यतो हि पुलुतात् प्राक् संज्ञायां च तत्काला एव भवन्ति। एवं रूपेण अत्र विचारितं भवति। वस्तुतः अत्र यः दोषः दत्तः कार्यकालपक्षमादाय यथोद्देशपक्षमादाय तत्र समाधानं दत्तं वर्तते। अत्र प्रश्नः भवति यत् अयं कार्यकालपक्षः कथं समाश्रितः। तत्र उच्यते यतोहि यत्र लक्ष्यस्य सिद्धिः कार्यकालपक्षमादाय भवति तत्र कार्यार्थत्वात् संज्ञापरिभाषस्य कार्यकालपक्षस्य आश्रयणं भवति। यत्र च तथा नास्ति तदा तत्र यथोद्देशपक्षमादाय तत्र प्रयोजनं सिद्ध्यति। अतेव भाष्यकारः अन्ये च तत्र टीकाकाराः ये सन्ति तेपि संज्ञापरिभाषं तत्र यत्र यतोहि तत्र यथोद्देशपक्षविषये एवं भूता चर्चा वर्तते। यदा अनुद्देश्य प्रयोजन विशेषं प्रयोजन मात्रं अभिसंदाय यत्र कार्यं भविष्यति तत्र अग्रे किञ्चित् प्रयोजनं वर्तते इति मत्वा तत्र संज्ञापरिभाषा विषये यथोद्देशपक्षः आश्रियते। यत्र च तत्र एवं भूतः कश्चन यः एतस्य अत्र प्रयोजनं नास्ति अतः तस्मिन् विषये यदा उदासीनः भवति तस्मिन् पक्षे तस्मिन् विषये तत्र कार्यकालपक्षः स्वीक्रियते इति कैयटमतेन। नागेशभट्टः तत्र भिन्नं वदति। सः कथयति तत्र यदा विधिवाक्ये तेषां ये यानि यानि सूत्राणि तत्र स्वकीयं बोधं कारयन्ति तेन तेन सूत्रेण परिभाषासूत्रेण संज्ञासूत्रेण तेषां विषये तत्र यथोद्देशपक्षः भवति। येषां तत्र तत्र उपस्थितिः न भवति तेषां विषये तत्र कार्यकालपक्षः। एवं रूपेण समाधानं तेन दत्तं वर्तते। इत्थम् एवं भूतः विचारः जातः। अधुना तत्र भिन्नः विचारः प्रवर्तते। कथं पुनरिदं विज्ञायते इदादयो यद्विवचनम् इति आहोषि इदाद्यन्तं यद्विवचनम्। तत्र यतो हि सूत्रं यद्वर्तते ईदुदे द्विवचनं प्रगृह्यं वर्तते। एतस्य वृत्तिः तत्र भट्टोजिदीक्षितप्रभृतिभिः तत्र समाश्रिता वर्तते यत् अत्र ईदुदेदन्तं द्विवचनं प्रगृह्यं स्यात्। अत्र ईदुदेद् यद्विवचनं तत्प्रगृह्यं स्यात्। आहोसित इदाद्यन्तं यद्विवचनं तत्प्रगृह्यं स्यात्। अत्र भट्टोजिदीक्षित प्रभृतयः द्वितीयं पक्षम् आश्रितवन्तः। अतैव यत्र वृत्तिः तैः विहितः वर्तते ईदुदेदन्तं द्विवचनं प्रगृह्यं प्रगृह्यसंज्ञं स्यात् एव रूपेण। भाष्यकारः तदेव निश्चेतुम् अत्र जिज्ञासते। अत्र किं करणीयम्? इदादयः यद्विवचनं ते प्रगृह्यसंज्ञाः भवन्ति यमरूपेण व्याख्यानं करणीयम्, अथवा इदाद्यन्तं यद्विवचनं तत् प्रगृह्यं स्यात् एवं रूपेण व्याख्यानं करणीयं। किं करणीयम् अत्र? कश्चात्र विशेषः प्रश्नः भवतु। नाम कोऽपि पक्षः भवतु, तत्र
प्रथम पक्ष स्वीकारे द्वितीय पक्ष वा स्वीकारे का हानि कश्च विशेष इति विषय कश्चात्र विशेष इति प्रश्न वर्तते। तत प्रथमं पक्षम आदाय विचार भवति ईदादयो द्विवचनं प्रक्रिया इति चेत् अन्त्यस्य विधिः अर्थात ईदादया द्विवचनं प्रगृह्यं स्यात् यदा उच्यते तर्हि अन्त्यः यः ईकारः ऊकारः एकारः द्विवचनः द्विवचन भवति द्विवचनं भवति तदैव प्रगृह्य संज्ञा स्यात् अन्यथा न स्यात् व्याख्याति तथा एतत् वार्तिकं भाष्यकारः ईदादयः द्विवचनं प्रगृह्या इति चेत् अन्तस्य प्रगृह्य संज्ञा विधेया पचेते इति पचेथे इति अत्र पचते पचेते पचन्ते पचसे पचेथे पचद्वे एवं रूपेण भवति तत्र पचेते पचेथे एतौ द्वाव प्रयोगौ द्विवचनान्तौ भवतः तो पचेते इति पचेथे इति इति विग्रह विषये तत्र ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रस्य प्रवृत्तिर् न स्यात् कथं न स्यात् यतो हि अत्र ते घटका यः एकारः थे घटका यः एकारः सः तत्र द्विवचनं न भवति तत्र आथे तत्र एते सति एथे एते इति द्विवचनं भवति अतः द्विवचनत्वाभावात् अत्र प्रगृह्य संज्ञा न भविष्यति अत्र प्रकृति भावोपि न स्यात् तेन अतैव कैयटः अपि व्याख्याति एकारः अत्र द्विवचनं न भवति अपि तु तस्यान्तः भवति अत्र एकारः तस्य अर्थात् द्विवचनस्य अन्तः भवति इत्यर्थः फलतः अत्र सूत्रस्य प्रवृत्तिः न भवति भाष्यकारः कथयति समाधानम् आदाय वचनात् भविष्यति अर्थात् अत्र द्विवचन शब्दः द्विवचना वयवे रूढा भविष्यति द्विवचन ग्रहण सामर्थ्य यद्यपि एकारः पचेते इति पचेते इति इत्यत्र द्विवचनं नास्ति किन्तु द्विवचनस्य अवयवः भवति इति कृत्वा द्विवचन अवयवोऽपि द्विवचनस्य तत्र तथा आरोपात् तत्र कार्यस्य विधानं भवितुम् अर्हति एवं रूपेण व्याख्याति उच्यते तत्र एवं व्याख्यानं न कर्तुं शक्यते कथं न कर्तुं शक्यते यतो हि सामर्थ्यपरिकल्पनं तदैव भवति यदा तादृशः कश्चन अन्यः प्रयोगः न लभ्यते अत्र तु प्रयोगः अस्ति एव अस्ति वचने प्रयोजनं किं प्रयोजनं वर्तते खट्वे इति माले इति अत्र खट्वा शब्दः माला शब्दः तत्र यदा अत्र औ विभक्ति आयाति तदा औ इति स्थाने शी इति आदेशः भवति तो शी आदेशः औ इत्यस्य स्थाने भवति तो तेन माला ई एवमेव तत्र खट्वा ई इति भवति गुणेशति खट्वे माले इति रूपे भवतः अत्र विचारः भवति यत् अत्र एकारः तत्र द्विवचनः वर्तते तो द्विवचनत्वस्य तत्र सत्वात् ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रस्य तत्र चरितार्थः भवति अतः तत्र द्विवचन शब्द सामर्थ्यात् अत्र तथा कल्पना न कर्तुं शक्यते एवं रूपेण अत्र विचारः भवति फलतः अत्र एतस्मिन् पक्षेपि सूत्रस्य व्यर्थता नास्ति फलतः एतद् व्याख्यानं कर्तुं शक्यते किन्तु हानिः का भवति हानिः इयमेव भवति यत् एवं भूतेषु प्रयोगेष्वेव एतस्य सूत्रस्य प्रवृत्ति स्यात् पचेते इति पचेथे इति एवं भूताः ये प्रयोगाः सन्ति तेषु एतस्य सूत्रस्य प्रवृत्तिर्न स्यात्
अतः अव्याप्ति दोष जायते। अतः अयम पक्ष शोभन नास्ति तर्कसंगत नास्ति। यतो हि सर्वेषां प्रयोगाणां यत्र ग्रहणं भवितुमर्हेत् स एव पक्षः शोभना वक्तुं शक्यते। अतः भाष्यकारः कथयति अस्तु तर्हि इदाद्यन्तं यद्विवचनम् अयं पक्षः स्वीकरणीयः। अर्थात् ईदन्तम् ऊदन्तम् एदन्तं यद्विवचनं तत् प्रगृह्यं स्यात्। ईदन्तस्य ऊदन्तस्य ईदन्तस्य द्विवचनस्य प्रगृह्यसंज्ञा भवति। पचेते इति पचेते इति अत्र द्विवचनान्तं पदं भवति। पचेते इति पचेते इति तत्रापि भवति। खट्वे माले इत्यपि भवतः। अतः अत्र कुत्रापि न कश्चन दोषः। अत्र उच्यते ईदाद्यन्तम् इति चेत् एकस्यैव विधि। अर्थात् ईदाद्यन्तम् इति चेत् एकस्यैव प्रगृह्यसंज्ञा विधेय। खट्वे इति माले इति अर्थात् एकस्य नाम केवलम् ईकारस्य ऊकारस्यैव स्यात्, सम्पूर्णस्य न स्यात्। तेन ईदेतोः केवलयोरेव सम्भवः। वचनसामर्थ्यः तयोः सिद्ध्यति। एकारान्तस्य द्विवचनस्य पचेते इत्यादौ सम्भवात् अत्र तु भवितुमर्हति, किन्तु खट्वे इत्यत्र न सिद्ध्यति इति अयं दोषः। खट्वे इति माले इति अत्र तत्र एवं भूतः तत्र नास्ति। यतोहि तत्र यद्विवचनं वर्तते तत्र ईदन्तं नास्ति, एदन्तं नास्ति, अत्र एदन्तं नास्ति। यतोहि तत्र केवलम् एकारमात्रं वर्तते। पचेते इत्यत्र तु एते इति स्वरूपं वर्तते। अतः तत्र एकारः एदन्तः भवति, किन्तु खट्वे इति माले इति अत्र न भवति। तो कथमत्र प्रगृह्यसंज्ञा प्रवर्तेत इति प्रश्नः। अत्रोच्यते स्वयमेव समादधाति वार्तिककारः न वा आद्यन्तवत्वात्। अर्थात् अत्र दोषः नास्ति। कथं नास्ति? आद्यन्तवत्वात्। आद्यन्तवत् एकस्मिन् कार्यं भवति इति एकस्यापि भविष्यति। तात्पर्यं किम्? यतोहि यत्र द्विवचनान्तं यत्र ईदन्तम् ऊदन्तम् एवदन्तम् तत्र द्विवचनं वर्तते, तत्र साक्षात् तस्य प्रगृह्यसंज्ञा भविष्यति। यच्च साक्षात् द्विवचनं नास्ति ईदन्तम् ऊदन्तम् एदन्तम् तत्र आद्यन्तवदे कस्मिन्निति सूत्रेण तत्र आद्यन्तवद्भावः भविष्यति। तत्र तु आद्यन्तवद्भावात् तत्र ए इत्येव एदन्तत्वेन स्वीक्रियते, उ इत्येव ऊदन्तत्वेन, ई इत्येव अग्नि इत्यत्र ईकारः अग्नि इति। अत्र अग्नि घटकः ईकारः यद्यपि तत्र ई मात्र वर्तते द्विवचनं तत्र, तथा व्यवदेशोद्भावेन सोऽपि ईदन्तत्वेन स्वीक्रियते। अदेव अत्र उच्यते इत्थं यत् यः तत्र यद्विवचनं केवलम् एकमेव भवति तस्या भवति, यच्च द्विवचनान्तं भवति तस्यापि भवति, एवं रूपेण तथा स्वीक्रियते। अर्थात् ईदन्तम् ऊदन्तम् एदन्तं भवति तस्या भवति, केवलम् ई मात्रम् ऊ मात्रम् ए मात्रं भवति तस्यापि भवति, एवं रूपेण तत्र स्वीक्रियते। पुनः अपि अपरः पक्षः भाष्यकारः वदति अथवा एवं वक्ष्यामि ईदाद्यन्तम् अर्थात् अयं पक्षः स्वीक्रियते। अर्थात् ईदुदे द्विवचनम् इत्यत्र ईदाद्यन्तम् इति पाठः भवति। ईदाद्यन्तं यद्विवचनान्तं तत् प्रगृह्यं स्यात्, एवं रूपेण व्याख्यानं क्रियते। एवं रूपं व्याख्यानं यदा क्रियते तत्र किं स्यात्? वार्तिककारः तत्र कथयति ईदाद्यन्तं द्विवचनान्तम् इति चेत् उच्यते लुक् प्रतिषेधः। यत्र लुक् भवति तत्र प्रतिषेधः स्यात्। ईदाद्यन्तं द्विवचनान्तम् इति चेत्
लुक प्रतिषेधो वक्तव्य कुत्र लुक भवति यथा कुमारियोः अगारम कुमार्यगारम बद्धोः अगारम बद्धगारम अत्र सप्तमी तत्पुरुष समास अत्र ईकार तत्र द्विवचनस्य लोपः भवति अत्र ईकारः हुकारः तु वर्तते किंतु यह यह यद द्विवचन द्विवचने यह प्रत्ययः भवति ओस् प्रत्ययः तस्य लोपः भवति सुपो धातु प्रातिपदिको इत्यनेन अत्र अत्र प्रतिषेधः करणीयः अन्यथा अत्रापि स्यात् एतद् हि ईदाद्यन्तं श्रूयते अत्र तत्र यतो हि प्रश्नः भवति यदा लोपः संजातः तत्र ईकारस्तु वर्तते किन्तु सः जो ईकारः उकारः एकारः तत्र द्विवचनान्तं कथं स्यात् तदा उच्यते प्रत्ययलोपे प्रत्ययलक्षणेन तो प्रत्ययलोपे प्रत्ययलक्षणेन अत्र भवति यद्यपि इत्थमपि तत्र वक्तुं शक्यते यत् प्रत्ययलोपे इत्यस्य प्रवृत्ति कथं स्यात् यतो हि अत्र लुम्ता तत् यतो हि लुक् भवत् अत्र सुपोधातु प्रातिपदिको इत्यनेन तत्र लुक् भवत् तो लुक् सति तत्र लुम्ताङ्गस्य प्रति तत्र प्रतिषेधस्य प्रवृत्ति कथं स्यात् कथं भाष्यकारः कथितवान् ईदिदात्यन्तो इदिवाचन इति चेत् लुकि प्रतिषेधो वक्तव्य अत्र कारणमस्ति तत्र यद् अङ्गकार्यं तन्न भवति अङ्गभिन्नं यत् कार्यं तद् भवति अत्र प्रगृह्यसंज्ञाविधानं यत् कार्यं तत् अङ्गोद्देशकं कार्यं नास्ति अत एव तत्र लुम्ताङ्गस्य इत्यस्य वृत्तिर्वर्तते लुमता शब्देन लुप्ते तन्निमित्तम् अङ्गकार्यं न स्यात् तो अत्र अङ्गकार्यं नास्ति यतो संज्ञाविधानम् अङ्गकार्यं न विद्यते अतः अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन तत्र ओस् विभक्तिम् आदाय कुमारी अगारं वधू अगारम् इत्यवस्थायां तत्र यणसन्धेः प्रागेव अत्र प्रगृह्यसंज्ञा भविष्यति कृतगृहे प्रकृतिभावः भविष्यति तेन कुमारी अगारं वधू अगारम् इत्यपि रूपं स्यात् अत्रोच्यते तो एतद् हि इदाद्यन्तं श्रूयते द्विवचनान्तं प्रत्ययलक्षणे एवं रूपेण समाधानम् अत्र कृतम् एतस्य आक्षेपस्य समाधानं वार्तिककारः तत्र अनेन वार्तिकेन विदधाति सप्तम्यामर्थग्रहणं ज्ञापकं प्रत्ययलक्षणप्रतिषेधस्य सूत्रं वर्तते ईदूतौ च सप्तम्यर्थे अत्र ईदूतौ च सप्तमी इत्येव स्यात् अर्थे इति कथनं किमर्थं वर्तते सप्तम्यर्थे यद् उक्तं वर्तते तेन ज्ञायते यत् प्रगृह्यसंज्ञायां प्रत्ययलक्षणं न भवति अन्यथा अत्रापि तथा स्यात् तदेव तत्र सोमो गौरी अधिश्रितः इत्यत्र मामकी तनु अत्र सुपांशुलुक् इत्यनेन सप्तम्याः लुक् संजातः अत्रापि सप्तम्यर्थः वर्तते तो अत्र सप्तमी स्वयमेव तत्र प्रत्ययलोपे प्रत्ययलक्षणेन स्यात् ईदन्तं वर्तत एव प्रगृह्यसंज्ञा स्यात् पुनः अत्र अर्थग्रहणस्य का आवश्यकता अर्थग्रहणं व्यर्थीभूय कल्पयति यत् प्रगृह्यसंज्ञाप्रयोगविषये प्रत्ययलोपे प्रत्ययलक्षणं इति सूत्रं न प्रवर्तते यदा न प्रवर्तते तदा यः प्रयोगः दत्ता वर्तते सोमो गौरी अधिश्रितः मामकी तनु तत्र गौरी इत्यत्र द्विवचनस्य बोधः न स्यात् फलतः तत्र ईदु सुप्तम्यर्थे इति सूत्रेण अत्र प्रगृहसंज्ञा न स्यात् अत एव अर्थग्रहणं क्रियते यतो हि यः शिष्यते सलुपमानार्थः विधायी अत्र सुपां सुलुक् इत्यनेन यद्यपि सप्तम्याः लुक् संजातः तथापि अत्र यः अवशिष्टः गौरीशब्दः वर्तते
सह सप्तम्यर्थमपि बोधयति एवं मामकी तनु इत्यत्राय मामकी शब्द तदर्थम बोधयति फलतः अत्र विदुषौ च सप्तम्यर्थे इति सूत्रेण प्रगृह्य संज्ञा जायते एवं रूपेण तत्र विचारः सज्जः अतः तत्र अर्थग्रहणं वर्तते प्रश्नः भवति यदा प्रगृह्य संज्ञा प्रकरणे प्रत्ययलो प्रत्यय लक्षणे नैव कार्यं सिद्ध्यति तर्हि अर्थग्रहणं न भवतु अर्थग्रहणस्य प्रत्याख्यानं भवतु नाम तत्र यतो हि अर्थग्रहणे तत्र गौरवमपि भवति अतः अर्थग्रहणस्य आवश्यकता नास्ति एवं रूपेण अर्थग्रहणस्य प्रत्याख्यानं पूर्वं कथयति अतएव तत्र भाष्यकारः कथयति तत्र हि ज्ञापकार्थम् अर्थग्रहणं कर्तव्यम् अर्थात् अर्थज्ञापार्थं यत् अत्र प्रगृह्यसंज्ञा विषये प्रकरणे प्रत्ययलक्षणं न भवति एवं रूपेण तत्र ज्ञापनार्थम् अर्थग्रहणं कर्तव्यं वा तत्रोच्यते न कर्तव्यम् ईदादिभिर्द्विवचनं विशेषयिष्यम् अर्थात् ईदादयः द्विवचनम् इत्यस्य विशेषणाः विशेषणानि भवन्ति यदा विशेषणानि भवन्ति तदा येन विधिस्तदन्तः सूत्रेण तत्तदन्तविधिः स्यात् ईदन्तम् ऊदन्तम् एदन्तम् यद्विवचनम् तदन्तम् प्रगृह्यसंज्ञम् स्यात् यदा एवम् अर्थः क्रियते तदा काचन हानिः भवति अतएव भाष्यकारः कथयति इदादिभिर्द्विवचनं विशेषयिष्यामः इदादिविशिष्टेन च द्विवचनेन तदन्तविधिर्भविष्यति ईदाद्यन्तं यद्विवचनं तदन्तं प्रगृह्यं स्यात् एवं रूपेण तत्र विचारः अनेन तत्र समाधानेन यद्यप कश्चन दोषः न प्रतीयते तथापि भाष्यकारः एकम् अपरं दोषम् आदाय उपस्थितो भवति एवमपि अशुक्ले वस्त्रे शुक्ले संपद्येताम् इति विग्रहे यतो हि तत्र एवं भवति तत्र क्री भू आस एतेषां तत्र शुक्ली भवति शुक्ली करोति शुक्ली शुक्ल्यस्ति एवं रूपेण तत्र प्रयोगः भवति अत्र शुक्ल्यास्त्यां शुक्ली आस्ताम् एवं तत्र स्वरूपं वर्तते तो अत्र शुक्ले शब्दः द्विवचनान्तः अशुक्ले वस्त्रे शुक्ले सम्पद्येताम् तस्य लोपः जायते तेन शुक्ली तत्र चि प्रत्यये कृते सति शुक्ली आस्ताम् इति भवति अत्र शुक्ली शब्दः तत्र तत्र द्विवचनान्ते अर्थे वर्तते अत्रापि प्रगृह्यसंज्ञा भविष्यति अत्र हि ईदादि च द्विवचनम् अत्र ईदादि द्विवचनं भवति तदन्तं च भवति प्रत्ययलक्षणेन तदन्तं तत्र प्रत्ययलक्षणेन जायते एव अत्र दोषः स्यात् अत्रोच्यते यतो हि अत्र शुक्ले यत् वर्तते अत्रापि अक्रे अकृते शीभावे लुग् भविष्यति अर्थात् शीभावात् पूर्वमेव अत्र औ इति विभक्तेः तत्र लुग् भवति द्विवचनं यद् भवति तदा अत्र द्विवचनत्वमेव न स्यात् शी इति इत्यत्र अत्रोच्यते इह इदम् इह संप्रधार्य संप्रधार्यं लुक् क्रियतां शीभाव इति अर्थात् पूर्वं लुक् करणीयम् अथवा तत्र औ इति स्थाने शीभावः करणीयः किमत्र करणीयम् भाष्यकारः कथयति परत्वात् शीभावः यतो हि शीभावः शीभाव विधायकं यत् शास्त्रं तत् परं वर्तते लुग् विधायकं यत् शास्त्रं तत् पूर्वं वर्तते अन्यत्र अन्यत्र लब्धावकाशो एकस्मिन्
प्रयोगे युगपत प्रवृत्ति तुल्य बल विरोध अत्र तुल्य बल विरोध से सत्वात अत्र शी भाव स्यात् लुकनस्य तदा उच्यते पर नित्यंतरंगापवादन उत्तरोत्तरं बलीय इति नियमात् अत्र लुकयः वर्तते सः नित्यः वर्तते तत्र अवित्यस्यापि लुग्भ भवति शी भावे सत्यपि लुग्भ भवति तर्हि नित्यः लुक् कृते शी भावे प्राप्नोति अकृते प्राप्नोति तो कृताकृत प्रसंगी विधिर नित्यः इति नियमः वर्तते तत्र नित्यत्वात् अत्र लुक पूर्वं स्यात् शी भाव न भवेत् भाष्यकार समाददाति एवं नास्ति लुक अनित्यः वर्तते यतो हि यदा शी भाव भवति तदा शी भाव से लुक भवति यदा शी भाव न भवति तदा औत्य से लुक भवति तो अन्यस्य कृते शी भाव प्राप्नोति अन्यस्य अकृते शब्दांतर से प्राप्नुवन विधिर नित्य भवति अतः अनित्य तदा उच्यते शी भावोपि अनित्य नहि कृते लुक प्राप्नोति यतो हि लुक सति शी भाव से प्राप्ति न भवति लुग अभावे एव शी भाव भवति अतः लुगपि अनित्यः यदा उभयौ विधि अनित्यौ भवतः तदा किं स्यात् तदा नित्य कथनं तत्र तत्र असिद्ध तत्र असिद्धं भवति फलतः अत्र परत्वादेव बलाबल विचार करणीय पर कह भवति शी भाव अतः अर्थात अत्र परत्वा शी भाव भवति शी भावे कृते सति तत्र लुक् प्रवर्तते एवं तत्र विचार संजाते अत्र पुनः भाष्यकारः तत्र समाददाति अथापि कथति नित्यः लुक् स्यात् अर्थात लुक् तत्र कथञ्चित् नित्यः भवतुमर्हति कथम एवमपि दोषः वक्षते पद संज्ञायां अंतवचनम अन्यत्र संज्ञाविधौ प्रत्यय ग्रहणे तदंत विधि प्रतिषेधार्थम् अग्रे तद्वार्तिकम् आगमिष्यति यत्र पद संज्ञा विषये अंतवचनम अन्यत्र संज्ञाविधौ प्रत्यय ग्रहणे तदंत विधि प्रतिषेधार्थम् अदेव अत्र पद संज्ञार्थः सुप्तिगन्तं पदम् इत्यत्र यत् अंतवचनम् कर्वर्तते तो अन्यत्र संज्ञा विधौ प्रत्यग्रहणे तदंत विधि प्रतिषेधार्थम् तो इदं चापि प्रत्यग्रहणम् अयं चापि संज्ञा विधि अत्रापि प्रत्यग्रहण विषये शी भाव विषये तत्र इदुदिदन्त द्विवचनम् यद् वर्तते तत् प्रत्ययस्य ग्रहणं भवति अत्रापि संज्ञा विधि प्रगृह्य संज्ञा विधानं भवति अनेन सूत्रेण तो अवश्यं खल्वपि अस्मिन् पक्षे आद्यन्त भावः एषितव्यः अतः आद्यन्त भावः अत्र करणीयः एव फलतः अत्र यः द्वितीयः पक्षः अतएव तस्मादस्य मध्यम पक्षः द्वितीयः पक्षः कस्य द्वितीयः पक्षः ईदुदेदन्तं यद्विवचनं तदन्तं प्रगृह्यं स्यात् एवं यः पक्षः वर्तते स एव पक्षः अत्र सिद्धान्तसिद्धः भवति अतः स एव पक्षः अत्र आश्रियते अतएव भाष्यकारः कथयति तस्मात् अस्तु स एव मध्यमः पक्षः अर्थात यस्य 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 पक्षस्य स्वीकारे न काचन हानिर्भवति स एव पक्षः आश्रेणीयः स च भवति द्वितीयः पक्षः ईदुदेदन्तं यद्विवचनं तत्प्रगृह्यं स्यात् एवं रूपेण यद्व्याख्यानं वर्तते स एव पक्षः तत्र सिद्धान्तपक्षः स्वीक्रियते एवं रीत्या ईदुदेद्विवचनं प्रगृह्यम् अत्र विचारद्वयं सञ्जातम् प्रथमः विचारः तपरकरणस्य तो तपरकरणमपि आवश्यकं वर्तते यत् प्लुतानां प्रगृहसंज्ञा न स्यात् केवलं दीर्घाणामेव स्यात् ह्रस्वाणामपि न स्यात् एतदर्थं तत् तपरकरणं वर्तते अत्र ईदुदे दन्तम् ईदुदे द्विवचनं प्रगृह्यम् अत्र ईदुदे इति द्विवचनस्य विशेषणं भवति विशेषणत्वे सति अत्र येन विधिस्तदन्तस्य सूत्रेण अत्र तदन्त विधिः जायते तेन ईदन्तम् उदन्तम् एदन्तम् यद्विवचनम् दन्तम् प्रगृह्यम् स्यात् एवं रूपेण तत्र विचारः सञ्जातः अधुना अदसो मात् इति सूत्रम् वर्तते
तस्मात् पराभिभूतौ प्रगृह्य अवस्था इति तस्य वृत्ति। स्मात् अर्थात मात्, अत्र मात इति तो अदश संबंधी यह मकार तस्मात् पर यह ईकार उकार एकार सब प्रगृह्य से, किंतु अत्र ईदु द्विवचनम प्रगृह्यम् इति सूत्रात् ईदु इत्येव अत्र अनुवर्तते, इति अनुवर्तते, ऊत इति अनुवर्तते, एत तु न अनुवर्तते असंभवात्, यतो हि कुत्रापि मकारात् परः अदश संबंधिनः मकारात् परः एकारः कुत्रापि न भवति, यत्र एकारः भवति तस्य स्थाने ईकारः जायते, तत्र सूत्रमस्ति, तेन अत्र ईकारः एकारः तत्र ईकारः संपद्यते, तत्र सूत्रं वर्तते, अत्र तत्र सूत्रम् अस्ति यत् तेन अत्र तत्कार्यं संपद्यते, तत् सूत्रं वर्तते एत ईद बहुवचने, एत ईद बहुवचने इति सूत्रेण अदस संबंधे दकारात् परः यः एकारः तस्य स्थाने ईद भवति, तकारस्य च मकारः भवति बहुत विवक्षा, एवं तत्र एकारस्य अभावात् अत्र एकारः न अनुवर्तते, यद्यपि तत्र नियमः वर्तते तत्र योग एक योग निर्दिष्टानां सहैव प्रवृत्ति सहैव निवृत्ति, अत्र अदसो तत्र ईदुदे इति एक योग निर्दिष्टं वर्तते, अतः एकारं विहाय ईत ऊत इत्यनयोः अनुवृत्तिर्न भवितुम् अर्हति, तथापि क्वचित् एक देशोऽप्यनुवर्तते इति सिद्धान्तात् स्वरतत्त्व प्रतिज्ञानं केवलं ईत ऊत इत्येव भवति, अतः ईत ऊत इत्यनयोरेव अनुवृत्तिर्भवति, एत इत्यस्य अनुवृत्तिर्न भवति असंभवात्, एवं रीत्या तत्र ग्रन्थेषु प्रतिपादितं वर्तते। अत्रापि कश्चन एवं भूतः विचारः आगच्छति, तद्विचारं तं विचारं तत्र कात्यायनः प्रस्तौति, किं कथयति कात्यायनः, मात् प्रगृह्यायां तस्य असिद्धत्वात् अयावेकादेशप्रतिषेधः, तो मात् प्रगृह्य संज्ञायां तस्य ईत्वस्य ऊत्वस्य च असिद्धत्वात् अयाव एकादेशाः प्राप्नुवन्ति तेषां प्रतिषेधो वक्तव्यः, अमी अत्र अमी आसाते अमु अत्र अमु आसते, अत्र अमी इति अत्र ईकारः वर्तते, अपि च ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रात् तत्र ईत ऊत प्रगृह्यम् एतेषामेव तत्र अनुवृत्तिर्भवति, द्विवचनम् इत्यस्य अनुवृत्तिर्न भवति, तेन बहुवचन विषयेऽपि एतत् सूत्रस्य प्रवृत्ति भवति, अतएव अमि ईशा इति प्रयोगः दत्तः वर्तते, अमु आसाते तत्र अमि ईशा इति प्रयोगः प्रयोगद्वयं तत्र दत्तं वर्तते सूत्रे, सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्यां मध्यसिद्धान्तकौमुद्यां सर्वत्र तादृशः प्रयोगः वर्तते, अतएव अमि अत्र अमि आसते, अमु अत्र अमु आसते, अत्र अमु अत्र इत्यत्र तु तत्र द्विवचनं वर्तते, अमु आसते इत्यत्र स्त्रीलिङ्गे अमु इति स्वरूपं भवति, तस्य अत्र स्वरूपमस्ति, अमि अत्र अमि आसते इत्यत्र अमि उभयत्र बहुवचनस्य स्वरूपमस्ति, अमु अत्र अमु आसते अत्र स्त्रीलिङ्गे विषये
सह प्रयोग वर्तते अतएव तत्र उभयत्र प्रदर्शनमत्र जायते तत्र बहुवचनस्य प्रयोगः यद्यपि अमु अत्र इत्यत्र द्विवचनस्यापि वक्तुं शक्यते प्रयोगत्वेन किन्तु अमु आसते इत्यत्र आसते इति बहुवचनस्य प्रयोग आस्ते आसाते आस्ते अत्रैव अत्र आसते इति यः प्रयोगः वर्तेन ज्ञायते अमु इति बहुवचनस्य रूपं तत्र स्त्रीलिङ्गस्य रूपं वर्तते तो अत्र किं स्यात् तत्र इत्तु विधानं यद् वर्तते उत्तु विधानं यद् वर्तते तस्य असिद्धत्वं स्यात् यदा प्रगृह्यसंज्ञा यतो हि प्रगृह्यसंज्ञा विधायकं सूत्रं वर्तते अदसोमात् तत्र उत्त्वमत्त्व विधायकं यत् सूत्रं वर्तते तत् सूत्रं तत्र अष्टमाध्याये पठितमस्ति यतो हि तत्र सूत्रं यद् वर्तते अदसो सेर् धातु दोमः अदसो सेर दादु दोमह इति यत् सूत्रं वर्तते तत्सूत्रम् अष्टमाध्यायस्य द्वितीय पादस्य अशीतितमं सूत्रं वर्तते एवमेव तत्र यत् द्वितीयं सूत्रं वर्तते एत इद् द्विवचने एत इद् बहुवचने एतत् सूत्रमपि अष्टमाध्यायस्य द्वितीय पादस्य तत्र एकाशीतितमं सूत्रमस्ति परतः अनयोः सूत्रयोः तत्र असिद्धत्वं स्यात् पूर्वत्र सिद्धम् इति नियमस्य सत्त्वात् अतः अत्र यदा ईकारः उकारः स्यादेव नहि तर्हि तत्र प्रगृह्यसंज्ञा कथं स्यात् फलतः तत्र अय आदेशः अव आदेशः अर्थात् तत्र अदौ अत्र आव आदेशः स्यात् अदे अत्र अय आदेशः स्यात् एवं तत्र प्रसंगः स्यात् फलतः तत्र एतेषां प्रतिषेधः कथनीयः येन अय अव आव आदेशः न भवन्तु अत्र प्रगृह्यसंज्ञाविधानमेव अत्रोच्यते ननु च प्रगृह्यसंज्ञावचनसामर्थ्यात् अयादयो न भविष्यन्ति अर्थात यतो हि यत्र प्रगृह्य संज्ञा कथनमस्ति प्रगृह्य संज्ञा न स्यात् चेत् तर्हि एतत् सूत्रं व्यर्थं स्यात् व्यर्थी भूय तत्र कथयति तत्र ज्ञापयति यत् अत्र आदादयो न भवन्ति न भविष्यन्ति एवं रूपेण तत्र परिज्ञानं विदधाति तत्र कैयटा कथयति वचनार्थो हि सिद्धे नेदं वचनात् लभ्यम् अस्ति हि अन्यत् एतस्य वचनस्य प्रयोजनम् अर्थात् तत्र वचन सामर्थ्यात् तथा परिकल्पनं न कर्तुं शक्यते कदम यदा सूत्रं व्यर्थं भवति निरवकाशं जायते तदैव तत् परिकल्पनं कर्तुं शक्नोति किन्तु एवं नास्ति एतस्य सूत्रस्य वैयर्थता नास्ति कुत्र वर्तते यत् सिद्धे प्रगृह्यसंज्ञाकं तदर्थमेतस्य अर्थात् यत् सिद्धे प्रगृह्यसंज्ञाकार्यं भवितुमर्हति तत्स्य कुत्र एवं स्वरूपं वर्तते अणो प्रगृह्यः नासिकः एतस्य सूत्रस्य तत्र विधानं भवितुमर्हति अत्र पुनः तत्र शंका भवति नैकं प्रयोजनं योगारम्भं प्रयोजयति यद्ये तावत् प्रयोजनं स्यात् तत्रैव अयं ब्रूयात् अणो प्रगृह्यस्यानुनासिको अदसः न तत्र एकस्य प्रयोजनस्य सिद्धये तत्र सामान्यं सूत्रं नारभ्यते तत्र विशिष्टं सूत्रं तु आरभ्यते बहूनि सूत्राणि सन्ति तरी कथम भाष्यकार से कथन वर्तते नैकम प्रयोजनम योगारंभ प्रयोजन एकस्य प्रयोगस्य सिद्धये तत्र सूत्रारंभम न क्रियते यदा अनेकानि उदाहरणानि भवन्ति तदैव तत् सूत्रं क्रियते एतस्य किं तात्पर्यं यतो हि
वचो शब्द संज्ञायां वाक्यं वाच्यम इति रूपं निष्पद्यते। आलजाटजो बहुभाषणेत्र इत्यत् सूत्रं वर्तते। वाचिग्मिन् अत्र केवलम् एकस्य वाग्मीति प्रयोग सिद्धे तत् सूत्रं वर्तते। बहूनि एवं भूतानि सूत्राणि सन्ति, केवलम् एकस्य प्रयोग सिद्ध एव तत्कृतानि सन्ति। तो कथम नैकं प्रयोजनं योगारम्भं प्रयोजयति इति भक्ति भाष्यकारः। वस्तुतः तात्पर्य मिथ्यमस्ति यत् विशिष्टं सूत्रं तु आरभ्यते किंतु सामान्यं सूत्रं नारभ्यते। सामान्यं सूत्रं यत्र अनेकानि उदाहरणानि भवन्ति तानि साधयितुं तत्सूत्रम् उच्यते इति एतत् तात्पर्यं वर्तते। अदेव यदा तत्र केवलं एकमेव प्रयोजनं भवेत् तर्हि अणोप्रगृह्या प्रगृह्यस्यानुनासिकः अदसः न, एवं रूपेण सूत्रस्य स्वरूपं स्यात्। कथं तत्र सामान्यरूपेण सूत्रं वर्तते, अतः तत्र इत्थं न वक्तुं शक्यते यत् अणोप्रगृह्यनासिकः केवलम् एतदेव प्रयोजनम् एतस्य वर्तते, अतः वचनं व्यर्थं नास्ति। अनेन किं सिद्धं भवति? यत् तदसोमात् इति वचनं व्यर्थं स्यात्, व्यर्थीभूय एव कल्पयति यत् तत्र प्रगृह्या संज्ञावचनसामर्थ्यात् आयादयः न भविष्यन्ति, एवं रूपेण कल्पनं भवति। तदा उच्यते तत्र अग्रे अन्यत् प्रयोजनं प्रदर्शयति भाष्यकारः। प्रतिषेधात् वा अथवा प्रगृह संज्ञा क्रियताम आयोद वा इति प्रगृह संज्ञा भविष्यति विप्रतिषेध। अत्र आयादयः ये सन्ति, तो आयादयः भवन्तु प्रगृह संज्ञा वा भवतु, तो आयादयो तत्र अथवा प्रगृह संज्ञा क्रियताम आयादयो वा इति प्रगृह संज्ञा भविष्यति विप्रतिषेध। तो प्रगृह संज्ञा विप्रतिषेधेन कथम स्यात्? यतो हि प्रगृह संज्ञा बोधकं सूत्रं यद् वर्तते अदसो मात् तत्तु प्रथमाध्याये वर्तते। आयादय विधायकं एचो यवा यावः इति यत् सूत्रं वर्तते तत् सूत्रं तत्र षष्ठाध्याये वर्तते। सूत्रम षष्ठाध्याय वर्तते। षष्ठाध्याय से प्रथम पादस्य अष्टासप्ततितमं सूत्रम वर्तते। अतः परत्वं तत् कथं तत्र स्यात्? परत्वं तु एतस्यैव स्यात्, अर्थात् तत्र एचो एवा सूत्रस्यैव स्यात्। तो प्रगृह संज्ञा कृता यदि वा विप्रगृह संज्ञा भवति विप्रतिषेधेन, तस्य किं तात्पर्यम्? अत्र एतस्य तात्पर्यम् इत्थमेव प्रतीयते। परत्वेपि विप्रतिषेधः भवति, पूर्वविषयेपि विप्रतिषेधः भवति। इष्टस्थले कदाचित् पूर्वविप्रतिषेधेनापि कार्याणि भवन्ति। अत्र पूर्वविप्रतिषेधेन प्रगृह संज्ञा भविष्यति एवं तत्र भाष्यकारस्य कथनं प्रतीयते। तथैव साधयति नैष युक्तः विप्रतिषेधः, अर्थात् तत्र विप्रतिषेधः तत्र पूर्वविषये न कर्तुं शक्यते। कथं? विप्रतिषेधे परं कार्यम् इति सूत्रमस्ति। पूर्वा च प्रगृह संज्ञा परे आयादयः, प्रगृह संज्ञा तत्र पूर्वा पठिता वर्तते, अर्थात् प्रथमाध्याये प्रथमपादे पठिता वर्तते। आयादयः षष्ठाध्याये प्रथम पादे पठिताः सन्ति, ते तत्र स्वयमेव ते परा भवति, तो परा प्रगृह संज्ञा करिष्यते। कथम् अत्र एतस्य स्यात्? उच्यते सूत्र विपर्यासः कृतो भवति। सूत्र विपर्यासः कृतः भवति इत्यस्य किं तात्पर्यम्? अर्थात् तत् सूत्रं पूर्वं क्रियते इत्यर्थः। सूत्रस्य विपर्यासः तत्र स्थान परिवर्तनं क्रियते इत्येवं तत्र धन्यते। तदा उच्यते एवं तर्हि परैव प्रगृह संज्ञा कथम्?
यतो हि तत्र उपदेशस्तु एकस्य प्रथमाध्याय एकस्य षष्ठाध्याय यजुयवा इत्यस्य षष्ठाध्याय वर्तते प्रगीय संज्ञायाः कथनं तत्र प्रथमाध्याय वर्तते। उच्यते कार्यकालं संज्ञा परिभाषं यत्र कार्यं तत्र उपस्थितं द्रष्टव्यं प्रगृह्या प्रकृत्या इत्युपस्थितं इदं भवति अदसोमा यतो हि प्लुत प्रगृह्याचि नित्यं यत् सूत्रं वर्तते तस्य सूत्रस्य व्याख्यान समये तस्य लक्ष्य संस्कारक वाक्य विचार समये तत्र इति अदसोमात् इति सूत्रस्य तत्र प्रवृत्ति भवति। तो कार्यकाल पक्षे तस्य स्थाने अर्थात कृत प्रगृहा अचि नित्यम इस सूत्र व्याख्यान समये तस्य लक्ष्य संस्कार वाक्य निर्धारण समये तत्र अदसोमात् सूत्रस्य उपस्थितत्वात् अदसोमात् इति सूत्रं यद् वर्तते तत्सूत्रं षष्ठाध्यायस्य तत्र पञ्चविंशत्यधिक एकशततमं सूत्रं सिद्ध्यति तर्हि परं जायते। एचोयव इति सूत्रं यद् वर्तते तत्सूत्रं तत्र अष्टासप्ततितमं सूत्रं वर्तते। कार्यकाल पक्षश्रयाणस आश्रयणात् अदसोमाति सूत्रम पञ्चविंशत्यधिक एकशततमं सूत्रम तिष्ठति। तो अनया रीत्या तस्य परत्वं प्रगृह्य संज्ञायाः भवति अतः परत्वात् प्रगृह्य संज्ञा भविष्यति एतत् तात्पर्यं वर्तते। एवं तर्हि परै प्रगृह्य संज्ञा कथं कार्यकालं संज्ञा परिभाषं यत्र कार्यं तत्रोपस्थितं द्रष्टव्यं प्रगृह्या प्रकृत्या इत्युपस्थितं भवति उपस्थितम् इदं भवति अदसोमात् इति एवं रूपेण तत्र विप्रतिषेधे सति परं कार्यं भवति। भाष्यकारः कथयति एतदपि उचितं नास्ति एवमपि विप्रतिषेधः अयुक्तः। कथम् अयुक्तः? द्विकार्ययोगो हि विप्रतिषेधः न च अत्र एकः द्विकार्य युक्तः एवं एचाम आयादः इदितो प्रगृह संज्ञा अर्थात समाने कार्ये यत्र उभयोः सूत्रयोः उपस्थितिर्भवति तदा तत्र विप्रतिषेधः भवति अन्यत्र लब्धावकाशयोः एकस्मिन् युगपत् प्रवृत्ति प्रतिषेधः इति नियमः वर्तते। अतः तो द्विकार्ययोगः नास्ति अत्र तु न चात्र एकः द्विकार्ययुक्तः वर्तते यतो हि तेषां तत्र उद्देश्यं विधेयं च भिन्नं भिन्नं वर्तते। एचाम आयादयः भवन्ति ईदूतो प्रगृहसंज्ञा भवति अत्र विषयभिन्नत्वात् अत्र विप्रतिषेधः नास्ति इत्युच्यते। एवमेव तत्र अग्रेपि विचारः एतस्य विषये वर्तते यतो हि समयः तत्र अधिकः संजाये तस्य विचारे अत्रैव विरम्यते। पुनः तत्र श्वः एतस्य विषये सम्यक् विचारः भविष्यति अतः अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।